च नमस्येऽहं पितॄन् भक्त्या एव सन्त्यादिदेवताः देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वदोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सिभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैरुपहारनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्च्यन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्वृद्धित्यात्यन्तिकीं परां नमस्येऽहं पितॄन् मर्त्यैरर्च्यन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टा लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्च्यन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्रजापत्यप्रदायिनः नमस्येऽहं पितॄन् ये वै तर्प्यन्ते अरण्यवासिभिः वन्यैः श्राद्धैर्यतपाहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्टिकैर्धर्मचारिभिः ये संयत